नमस्ते मित्राणि, शुभसन्ध्या। तो बहुदिनात् परं वयम् अद्य पुनश्च मिलामः, यतोहि आफ्लैन् कक्षाकारणात् ऑनलाइन अपि कक्षा अपि न भवति स्म। किन्तु गतदिने अपि बहु कार्यमासीत्, यस्मात् कारणात् अपि अहम् ओएसएसटीडी आन्सर् की अपि न प्रेषितवान्। अद्य वयम् ओएसएसटीडी आन्सर् की विषये चर्चां कुर्मः। प्रायः संस्कृतप्रश्नपत्रे 60 प्रश्नाः सन्ति। 60 प्रश्नतः प्रायः प्रश्नद्वयं त्यक्त्वा प्रायः अ, 58 प्रश्नानां सप्रमाणेन सह अहम् अत्र उपस्थापनं करोमि। भवन्तः अपि भवतः सम्यक् उत्तरं किं भवति भवन्तः अपि ज्ञातुं शक्नुवन्ति। यथा सम्भवं भवन्तः वीडियो अपि शेर् कुर्वन्तु, येन अन्ये छात्राः अपि सम्यक् उत्तरं किं ज्ञास्यन्ति एव। नाम 60तः 58 अस्ति। प्रायः 58 प्रश्नानाम् उत्तरं समाधानम् अत्र भवति। तदपि प्रमाणेन सह पुस्तके कुत्र अस्ति तदपि अत्र अहं वदामि एव, कस्मिन् पृष्ठायाम् अस्ति तदपि सूचयामि। केवलं प्रश्नद्वयस्य अहं समाधानं न कर्तुं नाम तत्र न प्राप्तवान् एव। तर्हि आरम्भं कुर्मः। ये नूतनः सन्ति तेषां कृते निवेदनमस्ति, किञ्चित् सब्स्क्रैब् कुर्वन्तु। एतद् नूतनं भवति, यतोहि अत्र तथा पूर्वमपि वयं वीडियो न प्रेषितवन्तः। नूतनं चेनल् अस्ति, अतः एतत् सब्स्क्रैब् कुर्वन्तु। इतोपि भवन्तः संस्कृतशिक्षकनियुक्तिसम्पर्कीयसूचनां प्राप्तुम् इच्छन्ति चेत् इन्स्टाग्राम् मध्ये फलो कुर्वन्तु। पुनश्च यदि RHT भवतु, सीटेट् भवतु, तदर्थं यदि सिद्धतां कुर्वन्ति तर्हि टेलिग्राम् मध्ये प्रविशन्तु, ततः भवन्तः PDF आदिकं प्राप्स्यन्ति। तर्हि प्रारम्भं कुर्मः। पाणिनिना रचितः व्याकरणग्रन्थः कः? पाणिनिद्वारा विरचितः व्याकरणग्रन्थः कः? प्रश्नस्य उत्तरं भवति अष्टाध्यायी इति। संशयः नास्ति। व्याकरणस्य यद् अष्टाध्यायी ग्रन्थः अस्ति, तद् तस्य ग्रन्थस्य रचनाकारः भवति पाणिनिः एव। अन्यं सर्वं भिन्नं भिन्नं भवति एव। तेषु विषयेषु वयम् अग्रे चर्चां कदाचित् कर्तुं शक्नुमः। कुत्रचित् टङ्कणगतदोषः भवति, यतोहि बहु शीघ्रतया वयं कृतवन्तः, अतः टङ्कणगतदोषः अपि कदाचित् भवितुम् अर्हति एव। परवर्ती प्रश्नः पश्यन्तु। पञ्चतन्त्रस्य अध्ययनस्य कः उद्देश्यः? वयं किमर्थं पञ्चतन्त्रं पठामः? कौशलात्मकलक्ष्यमस्ति, सर्जनात्मकलक्ष्यमस्ति, ज्ञानात्मकलक्ष्यमस्ति, भावात्मकलक्ष्यमस्ति। अत्र पश्यामः चेत् सम्यक् विकल्पत्र किं भवति? पञ्चतन्त्रस्य अध्ययनस्य मुख्यं लक्ष्यमस्ति ज्ञानात्मकलक्ष्यम् इति। एतत् स्मरणे स्थापयन्तु। पञ्चतन्त्रपाठनस्य मुख्यं लक्ष्यं किं? ज्ञानात्मकलक्ष्यम्। ऑप्शन सी एव भवति सम्यक् उत्तरं। यदि भवन्तः प्रमाणरूपेण इच्छन्ति तर्हि भवन्तः शिक्षादानपद्धति ओडिशा सर्वकारपक्षतः यत् प्रकाशितं भवति, तस्य पृष्ठसङ्ख्या 111 तद् द्रष्टुमर्हन्ति। तत्र एतद् सम्यक् रूपेण उल्लिखितम् अस्ति। ज्ञानात्मक उद्देश्ये एव यत् पञ्चतन्त्रस्य पठनं ज्ञानात्मक उद्देश्येन सह सम्बन्धितः अस्ति इति। अतः अत्र सम्यक् विकल्पः भवति ऑप्शन सी एव। परवर्ती प्रश्नः अस्ति। स्पष्ट उच्चारणेन दक्षता प्रदानं ज्ञानात्मक, कौशलात्मक, भावात्मक, सृजनात्मक। पश्यामः चेत् अत्र समुचितविकल्पं भवति। अत्र अस्माकं कौशलात्मकम् इति। कौशलं भवति एकं, यतोहि उच्चारणम् एकं कौशलम् अस्ति। यथा श्रवणं, भाषणस्य पुनश्च पठनं, लेखनं, चतुर्षु कौशल अभ्यन्तरे एव भाषणकौशलस्य अन्तर्भुक्तः भवति उच्चारणम् इति। अतः सम्यक् विकल्पः अत्र भवति कौशलात्मकम् इति। अधिकं व्याख्यां न करोमि। कदाचित् आन्सर् की यदा सर्वकारपक्षतः उद्घोषिता भविष्यति तदनु कुर्मः एव। छात्रस्य एतत् भवन्तः द्रष्टुमर्हन्ति। पृष्ठसङ्ख्या एतस्य भवति 112 मध्ये तत्र कौशलात्मक इति उल्लिखितः अस्ति। तत्रैव एतत् वर्धितं भवति एव। परवर्ती प्रश्नः पश्यन्तु। 44 प्रश्नः अस्ति। छात्रस्य जिज्ञासा स्वतः प्रकाशः भवति। स्वयं व्याख्यानं, स्वयं पूर्णं, स्वयं निर्देशकं, पुनश्च स्वयं मूल्यायनं। विकल्पः किं भवति? सप्रमाणेन सह वदामि। तदर्थं भवन्तः पृष्ठसङ्ख्या यदि भवन्तः पश्यन्ति पुस्तके 113 तदनन्तरमेव अस्ति एव। 113 पृष्ठं यदि भवन्तः पश्यन्ति तत्र भवन्तः ज्ञातुम् अर्हन्ति यद् तत्र स्वयं व्याख्यानम् इति अस्ति विकल्पः। तत्र यदि भवन्तः पश्यन्ति ततः भवन्तः ज्ञातुम् अर्हन्ति सम्यक् विकल्पः किं भवति इति। अतः सम्यक् विकल्पः अत्र भवति स्वयं व्याख्यानम् इति। तत्र ऑप्शन मध्ये एव अस्ति। तत्र भवन्तः अपि स्वयं व्याख्यान इति 113 पृष्ठमध्ये यदि पश्यन्ति तत्र उल्लिखितः अस्ति स्वयं व्याख्याने एव छात्रस्य जिज्ञासा कथं स्वतः प्रकाशितं भवति इत्युक्ते स्वयं व्याख्यानद्वारा एव सम्पर्कितः भवति। परवर्ती प्रश्नः अस्ति। आधुनिकशिक्षादानप्रणाली अस्माकम् आधुनिकशिक्षादानप्रणाली केन सह सम्बन्धितः भवति? शिक्षककेन्द्रितः, छात्रकेन्द्रितः, गृहकेन्द्रितः, पुस्तककेन्द्रितः। सम्यक् विकल्पः इति भवन्तः अत्र पश्यन्ति। आधुनिकशिक्षादानप्रणाली अस्माकं छात्रकेन्द्रितः अस्ति।
शिक्षककेन्द्रित न भवति, गृहकेन्द्रित अपि न भवति, अत्र सम्यक् विकल्पः भवति छात्रकेन्द्रित इति। परवर्ती प्रश्नः अस्ति छन्दसः प्रयोगः दृश्यते। छन्दस्य प्रयोगं वयं कुत्र पश्यामः? वास्तविकरूपेण एतत् सर्वम् अत्यन्तं सरलं भवति। एतत् सर्वमपि अहं न कुत्रचित् प्राप्तवान्। वास्तविकरूपेण एतत् अत्यन्तं सरलमस्ति। एतदर्थं पुनश्च प्रमाणस्य आवश्यकता नास्ति। तस्मात् कारणात् अत्र अहं पृष्ठया संख्यां न वदामि। प्रश्नः अस्ति पश्यन्तु छन्दसः प्रयोगो दृश्यते। छन्दः कुत्र प्रयोगो भवति? पद्यसाहित्ये। यतोहि तत्र वाक्यमे प्रसिद्धं भवति ब्रूतबन्धरहितं पद्यं, क्षम्यतां ब्रूतबन्धरहितं गद्यं। छन्दस्य प्रयोगः पद्ये भवति, अतः सम्यक् विकल्पः अत्र पद्यम् इति भवति। वर्णस्य अध्ययनं भवति गद्ये, व्याकरणे, गीते, निबन्धे। वर्णस्य ज्ञानं वयं कुतः प्राप्नुमः? वर्णस्य ज्ञानं वयं व्याकरणे प्राप्नुमः। व्याकरणविषये यदा प्रारम्भिकसमये वयं पठामः तस्मिन् समये भवति। केषुचित् स्थानेषु एतदपि भवन्तः स्मर्तुम् अर्हन्ति, गद्यसाहित्ये इति अपि उल्लिखितः अस्ति। यतोहि गद्यस्य यदा अध्ययनं प्रारम्भः भवति तस्मिन् स्थाने अपि वर्णस्य उच्चारणम् अपि भवति। एतद् व्याकरणम् इति सम्यक् इति कुत्र उल्लिखितः अस्ति? संस्कृतशिक्षणशिक्षादानपुस्तकं पश्यन्तु, तत्र पृष्ठसङ्ख्या 115 अस्ति, तत्र अस्ति उल्लिखितः अस्ति वर्णस्य अध्ययनं केन सह सम्पर्कितं? व्याकरणम् इति भवति। अन्य भिन्नभिन्नपुस्तकेषु गद्यसाहित्यम् इति भवति, तत् प्रमाणरूपेण वयं कदाचित् नाम ग्रहीतुं न शक्नुमः एव। भाषाकौशले दृश्यते सामान्यश्रवणं, सम्भाषणाभ्यासः, लेखनविधिः, चयनात्मकः। भाषणकौशले एतेषु कः दृश्यते? भाषणकौशले यदि वयं पश्यामः तत्र सम्यक् विकल्पः भवति सम्भाषणाभ्यासः इति। नाम भाषणकौशलं दृश्यते सम्भाषणाभ्यासेन सह, यतोहि सम्भाषणाभ्यासं भाषणेन सह सम्बन्धितः भवति। अत्र सम्यक् विकल्पः सम्भाषणाभ्यासः इति भवति। एतस्य प्रमाणरूपेण भवन्तः पृष्ठसङ्ख्या 118 यदि भवन्तः पश्यन्ति पुस्तकं तत्र उल्लिखितः अस्ति एव। परवर्ती प्रश्नः पश्यन्तु मौखिकप्रणाली विभक्ता। मौखिकप्रणाली केन सह विभक्ता भवति? मौखिकप्रणाली कति भागेषु विभक्ता भवति? भागद्वयेन, भागत्रयेण, भागचतुष्टयेन, भागपञ्चकेन। अत्र सम्यक् विकल्पः भवति मौखिकप्रणाली प्रकृतपक्षे अस्माकं विभक्ता भवति 3 भागेषु। ते च किम् उच्यन्ते? उच्चारणं, सम्भाषणाभ्यासः, पुनश्च भाषणदक्षता इति। अतः सम्यक् विकल्पः भागत्रयेण इति भवति। तदर्थं भवन्तः पृष्ठसङ्ख्या 120 पश्यन्तु, संस्कृतशिक्षणशिक्षादानपद्धतिः, तत्रैव स्पष्टरूपेण उल्लिखितः अस्ति। अन्येषां मतं तु वयं न ग्रहीतुं शक्नुमः, यतोहि सर्वकारस्य पुस्तकम् अस्ति, तत्र यथा उल्लिखितं भवति तद्वदेव अस्माकं ग्रहणीयं भवति एव। परवर्ती प्रश्नं पश्यन्तु अनौपचारिकश्रवणम्। अनौपचारिकश्रवणं किं भवति? संरचनात्मक, सामान्य श्रवणं, सन्दर्भवाक्यश्रवणं, समस्यामूलकश्रवणं। पश्यामः चेत् अनौपचारिकं श्रवणं भवति अस्माकं सामान्यश्रवणम् इति। सामान्यश्रवणस्य कश्चन अंशः भवति एव अनौपचारिकश्रवणम् इति। क्षम्यताम्, अयं विकल्पः कुत्र विद्यते इत्युक्ते प्रश्नस्य समाधानं भवन्तः प्रमाण इति इच्छन्ति तर्हि पृष्ठसङ्ख्या 118 पश्यन्तु, तत्र उपलभ्यते एव। इङ्ग्रजीभाषया डॉक्टर् इति संस्कृतभाषायां किं भवति? दग्धु। वास्तविकरूपेण अत्र यः विकल्पः अस्ति सः विकल्पः कदाचित् प्रश्नपत्रे नास्ति, अत्र टैपिङ्ग् समये एव समस्या अभवत्, अतः अहम् एवं स्थापितवान्। अत्र सम्यक् विकल्पः दुहिता इति। इङ्ग्रजीभाषायां डॉक्टर्, संस्कृतभाषायां दुहिता इति भवति एव। अत्र विकल्पस्य किं भवति तदहं न स्थापयामि, भवन्तः सर्वे जानन्ति एव सम्यक् विकल्पः किं भवति इति। ओडियाभाषायां संस्कृतशिक्षा प्रारभ्यते प्राथमिकस्तरे, माध्यमिकस्तरे, उच्चमाध्यमिकस्तरे, स्नातकस्तरे। स्नातक इत्युक्ते +3 इति उच्यते एव। उच्चमाध्यमिके इत्युक्ते +2 इति उच्यते। माध्यमिक इत्युक्ते नवमी दशमी इति उच्यते एव। प्राथमिक इत्युक्ते प्रथमतः षष्ठीपर्यन्तम् आगच्छति एव। अतः सम्यक् विकल्पः भवति माध्यमिकस्तरे, यतोहि षष्ठी सप्तमीतः आरम्भः भवति, अतः सम्यक् विकल्पः अत्र भवति माध्यमिकस्तरे इति। परवर्ती प्रश्नं पश्यन्तु डेस् व्याकरणं स्मृतम्। अत्यन्तं सरलः प्रश्नः अस्ति, तस्य प्रमाण आवश्यकता एव नास्ति, मुखम् इति भवति। परवर्ती प्रश्नः अस्ति व्याकरणस्य नामान्तरं किम् अस्ति? अलङ्कारशास्त्रं, प्रस्थितिशास्त्रं, निरुक्तं, शब्दानुशासनम्। अत्र सम्यक् विकल्पः भवति व्याकरणं नाम शब्दानुशासनम् इति। सम्यक् उत्तरम् अत्र शब्दानुशासनं भवति एव। परवर्ती प्रश्नः अस्ति पश्यन्तु आरोहप्रणाली। आरोहप्रणाली आङ्ग्लभाषा किम् उच्यते इति। अत्र पश्यामः चेत् आरोहप्रणाली अस्माकम् उच्यते, भवन्तः अपि तत् पुस्तके अपि भवन्तः द्रष्टुम् अर्हन्ति। पुस्तके भवन्तः पृष्ठसङ्ख्या 140 इति भवति। 140 पृष्ठमध्ये भवन्तः एतत् द्रष्टुम् अर्हन्ति, एतस्य आरोहप्रणाली इति किम् इति उच्यते इति। अत्र सम्यक् विकल्पः चतुर्थविकल्पः भवति एव।
परवर्ती प्रश्नं प्रति गच्छामः। ह्यूरिस्टिक् प्रणाली पारंपरिको परियोजना विज्ञानभित्तिक अबरहो प्रणाली। ह्यूरिस्टिक् प्रणाली कीदृशी प्रणाली अस्ति इति अत्र प्रश्नं करोति एव। ह्यूरिस्टिक् प्रणाली इत्यस्य प्रमाणे यदि भवन्तः इच्छन्ति तर्हि पृष्ठसङ्ख्या 131 पश्यन्तु, तत्र उपलभ्यते एव। ह्यूरिस्टिक् प्रणाली विज्ञानभित्तिका अस्ति, मनोविज्ञानयुक्ता भवति, अतः सम्यक् विकल्पः भवति विज्ञानभित्तिका इति। परवर्ती प्रश्नं पश्यन्तु। भण्डारकरस्य मतेन अनुवादपद्धतिः मुख्यतः कतिविधा इति। डॉक्टर गोपालकृष्ण भण्डारकर महोदयस्य मतानुसारं अनुवादपद्धतिः मुख्यतः कतिविधा इति अत्र प्रश्नं करोति एव। द्विविधा, द्विविधा, त्रिविधा, चतुर्विधा, पञ्चविधा। सम्यक् विकल्पं ये जानन्ति अत्रापि लिखन्तु। अन्ते अपि भवन्तः कियत् अङ्कान् प्राप्नुवन्ति तदपि निश्चयेन सूचयन्तु। एकवारं पुनश्च वदामि, नूतन चैनल् अस्ति, अतः भवन्तः सब्स्क्रैब् इत्यादिकमपि कुर्वन्तु, यथाशक्यं भवन्तः शेर् अपि कुर्वन्तु एव। भण्डारकर मतानुसारं अनुवादपद्धतिः मुख्यतः चतुर्विधा इति भवति। एतत् भवन्तः सर्वे अवगच्छन्ति एव। तत्र व्याकरणाधारितपाठः, अभ्यासः, संस्कृतं मातृभाषा अनुवाद, पुनश्च मातृभाषातः संस्कृत अनुवाद, एवं प्रकारेण चतुर्षु भागेषु विभक्तः भवति। यदि सप्रमाणम् इच्छन्ति तर्हि पृष्ठसङ्ख्या 132 भवन्तः पश्यन्तु, तत्र उपलभ्यते एव। क्षम्यतां। परवर्ती प्रश्नं प्रति गच्छामः। 58 प्रश्नसङ्ख्या अस्ति। प्रत्यक्षपद्धति परिमार्जित शिक्षादानक्षेत्रे गृहीतानि सोपानानि। प्रत्यक्षपद्धतिः तु जानीमः वयं, गद्यशिक्षादान प्रयोगः भवति। तत्र परिमार्जित शिक्षादानक्षेत्रे कति सोपानानि सन्ति? 3, 4, 6, 7। अत्र पश्यामः चेत् उत्तमं विकल्पः भवति, सम्यक् विकल्पः अत्र भवति। प्रत्यक्षपद्धतिमध्ये प्रमुखरूपेण 3, नाम परिमार्जितरूपाणि कति सन्ति? 3 सन्ति एव। प्रमाणं यदि इच्छन्ति तर्हि पृष्ठसङ्ख्या भवन्तः 135, एतत् स्मरन्तु, 135 पृष्ठमध्ये एव तानि कानि सोपानत्रयं तत्र उल्लिखितम् अस्ति। नाम उपक्रमसोपानम्, उपस्थापना, प्रयोगः। इत्युक्ते हर्वटीय पञ्चपद्धतिमध्ये प्रस्तुति, उपस्थापना, तुलना, आत्मीकरण, प्रयोगः एवं पञ्चभागेषु विभक्तः आसन्। किन्तु परवर्ती समये तत्र परिवर्तनं भवति, उपक्रमः, उपस्थापना, अन्ते प्रयोगः। अतः सम्यक् विकल्पः अत्र भवति 3 इति। भवन्तः अपि द्रष्टुमर्हन्ति 135 पेज् मध्ये। संस्कृतभाषायाः पद्यभागे गृहीतः प्रत्यक्ष, परोः, आरोह, अवरोह। सम्यक् विकल्पः अत्र किं भवति? पद्यभागे कः गृहीतः अस्ति? परोक्षपद्धतिः इति। यतोहि प्रत्यक्षपद्धतिः गद्ये चलति, अतः न भवति। आरोह अवरोह चलति व्याकरणे, अतः सम्यक् विकल्पः भवति परोक्षे इति। अत्र भवन्तः यदि इच्छन्ति चेत् पृष्ठसङ्ख्या पश्यन्तु 138 भवति। 138 मध्ये उल्लिखितः अस्ति। सूत्रात् विस्तृतज्ञानं भवति। सूत्रात् विस्तृतज्ञानं भवति। परोक्षपद्धति, अवरोह पद्धति, प्रत्यक्षपद्धति, अन्वयपद्धति। अतः सम्यक् विकल्पः अत्र अपि भवन्तः वक्तुमर्हन्ति। सूत्रतः विस्तृतज्ञानं कुत्र प्राप्यते? व्याकरणसम्पर्के अस्ति। अत्र सम्यक् विकल्पः किं भवति? अवरोह पद्धतिः इति। यतोहि परोक्षे तु पद्ये, प्रत्यक्ष गद्ये, अन्वय पद्ये, अतः सम्यक् विकल्पः किं भवति? अवरोह इति। अत्यन्तसरलप्रश्नपत्रम् एव। अहं यदा प्रश्नपत्रं प्राप्तवान् तत्र एवं 10 निमेषाभ्यन्तरे समाप्तं कृतवान्। 60 प्रश्नानां समाधानं 10 निमेषाभ्यन्तरे एव अभवत् एव। वास्तविकरूपेण परीक्षां न लिखितवान्। नाम यदा प्रश्नपत्रं कश्चन प्रेषितवान् वाट्सप् द्वारा, तत्र अहं दृष्टवान् केवलं संस्कृतम्। अत्यन्तसरलाः प्रश्नाः सन्ति। एवं कदाचित् 5 प्रश्नानां कृते किञ्चित् मम चिन्तनं करणीयम् आसीत्, अन्येषां सर्वेषाम् अभवत् एव। अस्तु, अग्रे अस्ति 61 प्रश्नः अस्ति। पदच्छेदः क्रियते। पदच्छेदः कुत्र भवति? सम्यक् विकल्पः अत्र भवति व्याकरणे इति। पदच्छेदः वयं द्रष्टुं शक्नुमः व्याकरणे। तदर्थमपि एकं श्लोकमपि प्रसिद्धं भवति, व्याख्यानं षड्विधं स्मृतम् इति। पदच्छेद, पदार्थोक्ति, विग्रहो, वाक्ययोजना, आक्षेपार्थ, समाधानं, व्याख्यानं षड्विधं स्मृतं। व्याख्यानं षड्विधं श्रुतम् एवं प्रसिद्धं वाक्यं भवति। पृष्ठसङ्ख्या भवन्तः तदर्थं 142, एतत् स्मरन्तु, 142 मध्ये एतत् उल्लिखितम् अस्ति। परवर्ती प्रश्नं पश्यन्तु। अन्वयपद्धतिविधः। बहवः जनाः त्रिविधा इति स्थापयन्ति। तस्य कारणं किं भवति? कुत्रचित् उल्लिखितः अस्ति त्रिविधा इति, अन्वयव्यतिरेक इति। किन्तु वास्तविकरूपेण अन्वयपद्धतिः अहं बहुत्र दृष्टवान्, द्विविधा इति भवति। एकं भवति दण्डान्वय, अन्य एकमस्ति खण्डान्वय इति। अतः अत्र सम्यक् विकल्पः किं भवति? द्विविधा इति। प्रमाणरूपेण भवन्तः पृष्ठसङ्ख्या 144 द्रष्टुं शक्नुवन्ति एव। परवर्ती प्रश्नः अस्ति।
उदाहरणमाध्यमेन संज्ञानिरूपणं क्रियते। उदाहरणद्वारा कस्मिन् शिक्षादाने संज्ञायाः निरूपणं भवति। अवरोहो परोक्ष आरोहो अनुवाद। उदाहरणतः सूत्रपर्यन्तं गच्छामः वयं खलु, अतः सम्यक् विकल्पः भवति आरोहपद्धतिः इति। उदाहरणतः संज्ञां प्रति इत्युक्ते सूत्रं प्रति, अतः सम्यक् विकल्पः भवति आरोहपद्धतिः इति। प्रश्नसङ्ख्या किमस्ति एतत् 63 अस्ति। 63 निमित्तं पृष्ठसङ्ख्या भवति 146। वास्तविकरूपेण अहं पृष्ठसङ्ख्या अन्यत्र स्थापितवान् लिखित्वा, अन्यथा ममापि स्मरणं न भवति कस्मिन् पृष्ठे किम् अस्ति। 146 पृष्ठमध्ये उल्लिखितः अस्ति उदाहरणतः संज्ञानिरूपणम् इति। आदर्शपाठः क्रियते। अनन्तरं 64, 65, 67 अग्रे अस्ति। इदानीं वयं सप्तषष्टिविषये चर्चां कुर्मः। आदर्शपाठे सस्वरपाठः क्रियते। आदर्शपाठः कुत्र भवति? तत्र सस्वरपाठः अपि भवति। क्षणमेकं। सस्वरपाठः इति सम्बन्धितः भवति पद्यपाठेन, पद्यपठनेन सह। अतः सम्यक् विकल्पः अत्र किं भवति? पद्यपाठे इति भवति। कदाचित् गद्यपाठे इति चिन्तयामः, केवलम् आदर्शं विचिन्त्य, किन्तु सम्यक् उत्तरम् अत्र भवति पद्यपाठे इति। परवर्ती प्रश्नः अस्ति उपक्रमः केन सह सम्बन्धितः भवति? एतेषु उपक्रमः अस्य आङ्ग्लभाषा उत्तरं किम् अस्ति? सम्यक् विकल्पः भवति इंट्रोडक्शन् इति, अत्र न संशयः कस्यचित् भवेत् एव। परवर्ती अस्ति ग्लोसरी इत्यस्य संस्कृतरूपं किम् अस्ति? सारांश, परिभाषा, संशोधनं, पूर्वज्ञानं। सम्यक् विकल्पः भवति परिभाषा इति भवति एव। पूर्वज्ञानं साधनं शिक्षादानस्य अध्ययनस्य प्रस्तावनायाः अर्थबोधस्य। पूर्वज्ञानं वयं कुत्र दद्मः? सम्यक् विकल्पः भवति प्रस्तावनायां। प्रस्तावनायाः सह एव पूर्वज्ञानस्य सम्पर्कः भवति एव। लता तृतीय एकवचनम्, अत्र वास्तविकरूपेण प्रमाणस्य आवश्यकता एव नास्ति एव, अतः अहं प्रमाणं न स्थापयामि। लता तृतीय एकवचनं लतया। गुणीन् परवर्ती प्रश्नः अस्ति गुणीन् षष्ठी बहुवचने किं रूपं सिद्धं भवति? गुणिना, गुणिना, गुणिनां, गुणीनां, गुणीषु। शब्दरूपसम्पर्के अस्ति, अतः भवन्तः कुत्रचित् अपि गुणीन् शब्दं द्रष्टुमर्हन्ति। षष्ठी बहुवचने गुणीनाम् इति भवति। बहवः दीर्घैकारः स्थापितवन्तः चेत् तत् अशुद्धं भवति एव। चतुर्न प्रथमायां, न इत्युक्ते नपुंसकलिङ्गे इति भवति, एतत् ज्ञातव्यमेव। चतुर्शब्दस्य नपुंसकप्रथमायां किं भवति? चत्वारि, चत्वारः, चतस्रः, चतुर्भिः। सम्यक् विकल्पः अत्र भवति चत्वारि इति। यथा चत्वारि फलानि सन्ति। एकः, एका, एकं, द्वे, द्वौ, द्वे, द्वे, अनन्तरं क्षम्यतां, द्वौ, द्वे, द्वे, त्रयः, तिस्रः, त्रीणि, चत्वारः, चतस्रः, चत्वारि। एवं प्रकारेण तत्र चलति एव। एतत् स्मरणे स्थापयन्तु। एतत् पुल्लिङ्गे चत्वारः अस्ति, चतस्रः स्त्रीलिङ्गे अस्ति। परवर्ती प्रश्नः अस्ति तत्शब्दः स्त्रीलिङ्गे सप्तमी एकवचने किं भवति? तत्शब्दस्य स्त्रीलिङ्गे इति किं भवति? तस्याम् इति भवति। यथा नद्यां तस्यां। कृ प्लस् शत्रु प्रकृतिव्यत्ययसम्पर्कीय प्रश्नः अस्ति। कृ प्लस् शत्रु भवति कुर्वन् इति। मूलरूपं भवति कुर्वत्, अनन्तरं कुर्वन् इति भवति। आगमयुक्तल्यप् आगम्य। आगतवान् तवतु प्रत्ययः अस्ति, अतः न भवति। आगता त प्रत्ययः अस्ति, अतः सम्यक् विकल्पः भवति आगम्य इति। मातुलशब्दस्य स्त्रीरूपं किं भवति? मातुली, मातुला, मातुलात्, मातुलाय। अत्र वास्तविकरूपेण भवन्तः सम्यक् विकल्पः अत्र भवति मातुली इति। मातुली अथवा मातुलानि, अत्र मातुलानि नास्ति, अतः सम्यक् विकल्पः भवति मातुली इति। परवर्ती प्रश्नः अस्ति, पश्यन्तु। अभिसिञ्चति, संशोधनं करोतु। अभिसिम्यति, सिञ्चति, सिञ्चन्, अभिसरति। वास्तविकरूपेण अत्र अहमपि किञ्चित् कन्फ्यूस् अस्मि, यतोहि यः प्रश्नपत्रमपि प्रेषितवान् सम्यक् रूपेण न प्रेषितवान्, अतः तद् दृष्ट्वा अपि सम्यक् रूपेण तस्य दर्शनमपि न भवति स्म। अतः अहं चिन्तयामि अभिसिञ्चति इति सम्यक् भवति, यतो विकल्पान् सम्यक् रूपेण न दृष्टवान्, अतः संशोधनं कदाचित् बहु कष्टकरं भवति। यथा अन्येषां किं भवति, अन्य प्रश्नाः ये सन्ति संस्कृत पेडागोजी सम्पर्कीय, शिक्षणपद्धतिसम्पर्के, तत्र ज्ञानं सम्यक् रूपेण भवति, किं सम्यक् किं विकल्पः कुत्र भवति इति। किन्तु अशुद्धिसंशोधनमध्ये सम्यक् रूपेण तत्र शब्दस्य ज्ञानं न भवति चेत् विकल्पं स्थापयितुं न शक्नुमः। परवर्ती प्रश्नः अस्ति नर प्लस् इन, सम्यक् विकल्पः अस्ति नरेण इति। तथा युक्त एव किं सम्यक् रूपं भवति? तथैव इति शुद्धं भवति। भासस्य कृतयः भवन्ति। भासस्य कति नाटकानि प्रसिद्धानि इत्युक्ते भासस्य 13 नाटकानि प्रसिद्धं भवति एव। अस्ति पदेन प्रारब्धं काव्यं किम्? अस्ति पदेन प्रारब्धं काव्यं किं? रघुवंशस्य, रायस्य, कुमारसम्भव, ऋतुसंहारः। सम्यक् विकल्पः अत्र भवति कुमारसम्भवस्य इति। अस्ति उत्तर
सम्यक् विकल कुमारसम्भवम् अग्रे पश्यन्तु। भवभूतेः का रसः प्रसिद्धः भवति? भवभूते का रसः प्रसिद्धः इत्युक्ते करुणरसः प्रसिद्धः भवति। बाणभट्टस्य हर्षचरितमेका का भवति? बाणभट्टस्य यद् हर्षचरितम् अस्ति एका आख्यायिका भवति। काव्यस्य लक्षण इत्यादिकविषये अहम् एकं स्वतन्त्र वीडियो आनयामि। किं नामं काव्यं, काव्यस्य किं काव्यस्य काव्यं कति भागेषु विभक्तः भवति, तत्र गद्यं नाम किं, पद्यं नाम किं, चम्पू नाम किम्, एतेषु विषयेषु विस्तृतरूपेण एकवारं चर्चां कुर्मः एव। त्रिविक्रमभट्टस्य कृतिः भवति। त्रिविक्रमभट्टस्य कृतिः भवति एव नलचम्पू। अन्येषां रचनाविषये अन्यस्मिन् समये चर्चां कुर्मः। दण्डिनः प्रसिद्धग्रन्थः त्रयः इति भवति, तत् स्मरणे स्थापयन्तु। नैषधीयचरितस्य नायिका का अस्ति? वास्तविकरूपेण एतद् अहं किञ्चित् दृष्टवान् एव, ममापि स्मरणे न आसीत्। नैषधीयचरितस्य नायिका भवति दमयन्ती इति। गीतागोविन्दस्य सर्गसङ्ख्या 12। स्मरणे स्थापयन्तु। बहु क्षिप्रगत्या अहं तु वदामि किल 10 निमेषाभ्यन्तरे समाप्तवान् एव। कदाचित् ततोपि न्यूनम् आसीत् एव। यतोहि PDF आसीत् तत् अहं लिखितवान् किञ्चित्, सम्यक् किं भवति, सम्यक् किं भवति, अतः गतम्। अन्यथा तु बहु क्षिप्रगत्या कृतवान् एव। दशावतारेषु रामस्य अवतारसङ्ख्या का अस्ति? दशावतारेषु रामस्य अवतारसङ्ख्या का? 4, 3, 5, क्षम्यताम्। अत्र सम्यक् विकल्पेषु एव नास्ति, कदाचित् प्रश्नपत्रे स्यात्, अत्र नास्ति। अत्र अहं दृष्टवान् एव, तत्र किं दशावतारस्तुति +2 सिलेबस् मध्ये अस्ति, तत्र सप्तम अवतार इति वदति, सप्तमश्लोके एव अस्ति। अतः सप्तम अवतार इति वदति, अत्र विकल्पे नास्ति, अतः सम्यक् विकल्पः सप्तम इति भवति एव। भवन्तः स्वयमपि द्रष्टुम् अर्हन्ति। परवर्ती यः अनुच्छेदः अस्ति, वास्तविकरूपेण सः अनुच्छेदः अस्माकं किं भवति? हितोपदेश। हितोपदेशस्य प्रथमकथा भवति लुब्धकपोतकथा, तस्मात् एव गृहीता भवति हितोपदेशः। तत्र हितोपदेशे अपि एका लघुकथा भवति लुब्धकपोतकथा मध्ये। वृद्धव्याघ्रकथा इति तत्रैव उपलभ्यते। पान्थशब्दस्य कः अर्थः? पान्थशब्दस्य अर्थः भवति पथिकः इति। एकः वृद्धव्याघ्रः भवति, सः तस्य समीपे एकं कङ्कणं भवति। कथया सारांशं वदामि, तस्मिन् मार्गे गच्छन्तः ये पथिकाः सन्ति तान् आहूय स ददाति एव। अतः अत्र सम्यक् विकल्पः भवति, पान्थशब्दस्य अर्थः भवति पथिकः इति। कुहस्तः, कुशहस्तः, क्षम्यतां, कुशहस्तः, अत्र सम्यक् विकल्पः किं भवति? कुशहस्तः, तत्र समासः भवति बहुव्रीहिसमासः। कुशहस्त यस्य सः कुशहस्त इति भवति। भवतः समीपे यदि प्रश्नपत्रम् अस्ति तद् भवन्तः द्रष्टुम् अर्हन्ति। मत्समीपे तु प्रश्नपत्रं नास्ति एव, केवलं PDF आसीत्, तदपि डिलीट् जातं। सरस्तिरेः, सरःयुक्ततीरे सन्धिविच्छेदं वदति एव। सरःयुक्ततीरे, अतः सम्यक् विकल्पः सरःयुक्ततीरे। मारात्मके का विभक्ति भवति? अधिकरणे, निर्धारणे, विश्वास इति योगे, भावे सप्तमी। विकल्पः भवति विश्वास इति योगे सप्तमी, यतोहि अनन्तरं विश्वास इति सप्तः आगच्छति एव। त्वयि मारात्मके कः विश्वासः एवं वाक्यं भवति, यावत् मम स्मरणे भवति। अतः विश्वास इति पदयोगे सप्तमी भवति एव। परवर्ती धार्मिकेण का विभक्ति भवति? धार्मिकेण विभक्ति भवति अनुक्ते कर्तरि तृतीया, एतत् स्मरणे स्थापयन्तु। धार्मिकेण अनुक्ते कर्तरि तृतीया भवति। प्रमाणरूपेण भवतां समीपे यदि हितोपदेशः अस्ति, हितोपदेशं पश्यन्तु। तत्र प्रारम्भिकसमये प्रस्तावना, अनन्तरं लुब्धकपोतकथा, अनन्तरं तत्रैव एका कथा भवति वृद्धव्याघ्रकथा इति, तत्रैव उपलभ्यते अयम् अनुच्छेदः इति। अनन्तरं यः पद्यभागम् अस्ति, सः पद्यभागः वास्तविकरूपेण अस्माकं किम् अस्ति, कुतः इत्युक्ते अभिज्ञानशाकुन्तलस्य मङ्गलचरणात् परम् एव 6 श्लोकः अस्ति, यावत् मम स्मरणे अस्ति। तव इति शब्दस्य अत्र को अर्थः अस्ति? वास्तविकरूपेण श्लोकं तु अहं ज्ञातवान्, किन्तु PDF मध्ये श्लोकमेव नासीत्। मम सविधे अपि सम्यक् रूपेण किं तद् श्लोकमपि नासीत्, यस्मात् कारणात् अत्र किञ्चित् समस्या भवति एव। तव इति पदस्य, तव इत्यत्र का विभक्ति भवति? शेषे षष्ठी इति वक्तुं शक्नुमः। परवर्ती प्रश्नः अस्ति 97 एव। गीतरागेण कथं तृतीया भवति? एतस्य उत्तरं किञ्चित् संशयः अस्ति, अतः एतदपि किञ्चित् वयं स्थापयामः, यतोहि सम्पूर्णं वाक्यं दृष्ट्वा कदाचित् पदं कारकविषये वक्तुं वयं न शक्नुमः एव। अतः एतदपि किञ्चित् भवतु कन्फ्यूस् मध्ये। प्रत्ययः अस्ति रुप्लस्त ऋतः इति, ता प्रत्ययान्तः अस्ति। राजैव, राजायुक्त इव, राजैव इति भवति। अग्रे अस्ति दुष्यन्तः। वास्तविकरूपेण एतेषाम् उत्तरं वक्तुं न शक्नुमः,
यतोहि किं भवति पद्यभागं मम सविधे नास्ति। कारकसम्पर्कात् एव प्रश्नः अस्ति, किन्तु तत्र यदि समास अथवा प्रकृतिप्रत्ययसम्पर्कः भवति चेत् वक्तुं शक्नुमः। किन्तु कारकः भवति, अतः पूर्णवाक्यं ज्ञानं सर्वदा भवेत् एव। तथापि कदाचित् कर्तरि प्रथमा इति चिन्तयितुं शक्नुमः। यदि अस्ति चेत् तत्र भवन्तः अपि क्लिक् कर्तुं शक्नुवन्ति, अत्रापि संशयः एव भवति एव। परवर्ती प्रश्नः अस्ति, प्रश्नत्रयं प्रमाण अभावात् अहम् अन्तिमे स्थापितवान्। उद्बोधनविधि प्रयुज्यते। उद्बोधनविधि कुत्र दृश्यते इत्युक्ते उदाहरणे प्रायः भवति, उद्बोधनं भवति। प्रवचनविधि प्रयुज्यते। प्रवचनविधि कुत्र प्रयुज्यते? प्रवचनविधेः प्रयोगः कुत्र भवति? प्रतिकृति वाक्यप्रयोग परिभाषा विलोम शब्द। तद्वदेव वाक्यप्रयोगे अथवा परिभाषाक्षेत्रे दृश्यते। व्युत्पत्ति प्रदर्शते। व्युत्पत्ति कुत्र प्रचलति? अभिनयन न भवति, अनुवादक्षेत्रे अपि व्युत्पत्ति न भवति। अतः कदाचित् प्रकृतिप्रत्ययज्ञानेन अथवा क्रियाप्रत्ययप्रदर्शने व्युत्पत्ति भवति, किन्तु अधिकाधिकः द्वयमेव शुद्धमिति अहं चिन्तयामि। कदाचित् भवन्तः एतस्य सम्यक् उत्तरं किं भवति कमेण्ट् बाक्स् मध्ये वक्तुम् अर्हन्ति। यथा सम्भवं भवन्तः एतस्य शेर् कुर्वन्तु। मिलामः अग्रिमसत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, शुभरात्रिः।